अष्टौ गुणा पुरुषं दीपयन्ति प्रज्ञा सुशीलत्वदमौ श्रुतं च पराक्रमस्य बहुभाषिता च दानं यथाशक्ति कृतज्ञता च। अयि भूमान्याः अष्टगुणयुक्ताः प्रियाः श्रोतारः, आकाशवाण्याः संस्कृत साप्ताहिकी इति श्रव्य संस्कृत कार्यक्रमस्य अभिनवाङ्के अहं निधि तिवारी पुनरेकवारं पौनः पुन्येन भवतां समेषां स्वागतं व्याहरामि। कार्यक्रमस्यास्य प्रथमे सोपाने हितं मनोहारि च पद्यमेकम् आदाय भवतां पुरस्तात् उपस्थितोऽस्ति रूपलाल शर्मा। वरमेको गुणी पुत्रो न च मूर्खशतैरपि एकश्चन्द्रस्तमोहन्ति न च तारागणैरपि। अर्थात मूर्ख 100 पुत्रों की अपेक्षा गुणवान एक पुत्र ही अच्छा होता है। जिस प्रकार एक चंद्रमा ही संपूर्ण अंधकार का नाश कर देता है, जबकि असंख्य तारे भी अंधकार को दूर नहीं कर सकते। भवते शर्मणे साधुवादाः। प्रियाः बान्धवाः, साम्प्रतं प्रसङ्गप्रभागस्य अवसरो आगतः। उपक्रमेऽस्मिन् सुमधुरैः स्वरैः सङ्गीतैश्च अस्मान् प्रसादयति नरेन्द्रदत्त सेमवालः। पशूनां पतिं पापनाशं परेशं गजेन्द्रस्य कृतिं वसानं वरेण्यं जटाजूटमध्ये स्फुरद्गाङ्गवारिं महादेवमेकं स्मरामि स्मरारिम्। महेशं सुरेशं सुरारार्तिनाशं विभुं विश्वनाथं विभूत्यङ्गभूषं विरूपाक्षमिन्द्वर्कवह्नि त्रिनेत्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रं सदानन्दमीडे प्रभुं पञ्चवक्त्रम्। सुमधुरस्वरैः सर्वान् सन्तोषितवते धन्यवादाः। संस्कृतानुरागिणः प्रियाः श्रोतारः, भाषा भवेत् ज्ञानं वा संस्कृतिः भवेत् वार्ता वा, सर्वविधं ज्ञानं संसारे सञ्चारमाध्यमैः एव आधिक्येन सम्प्रसरति। स्मरन्ति एव श्रोतारः सञ्चारविशेषेण एव सङ्कलितः अस्ति अस्माकम् अग्रिमः साप्ताहिकी प्रभागः अपि। तावत् शृण्मः प्रभागम् यथाक्रमम् अधुना, यः प्रस्तूयते अस्माकं सहयोगिनया सुषमा शर्मणा। लोकसभया प्रवर्तमान वर्षाय राष्ट्रिय राजधानी क्षेत्र दिल्ली इति संशोधन विधेयकः अनुमोदितः। भारतदेशेन प्रतिपादितं यत् पाकिस्तानेन साकं सामान्य सम्बन्धान् सन्धारयितुं हिंसामुक्त वातावरणम् आवश्यकं वर्तते। ऋतुविभागेन मध्यप्रदेशे, छत्तीसगढ़े, महाराष्ट्रस्य विदर्भ क्षेत्रेषु भीषणातिभीषणवृष्टेः सञ्चेतना सम्प्रसारिता। राष्ट्रपति भवनस्य अमृतोद्यानं जनसामान्येभ्यः अगस्त 16 दिनाङ्कतः मासात्मकं यावत् उद्घाटयिष्यति। राज्यसभायां प्रवर्तमान वर्षाय प्रेस पत्र पत्रिका पञ्जीकरण विधेयकः पारितो जातः। डिजिटल व्यक्तिगत डेटा संरक्षण विधेयकः लोकसभायां प्रस्तुतः। औषधि संशोधन विधेयकः लोकसभायां प्रस्तुतः। महाजनस्य सम्पर्कः कस्य न उन्नतिकारकः, पद्मपत्रस्थितं तोयं धत्ते मुक्ताफलश्रियम्। यथा पद्मपत्रे स्थितः जलबिन्दुः मुक्ताफलत्वेन प्रतिभाति, तथैव
महाजन गुरूणां सम्पर्केण कस्योन्नति न साधयति। तावत् आयान्तु वयं चलामः स्वकीयं ज्ञानं संवर्धयितुं ज्ञानविज्ञान विभागं प्रति। अस्मिन् प्रभागे अस्माकं समक्षं विराजन्ते दिल्ली विश्वविद्यालयस्य प्राध्यापकाः डॉक्टर अभिनीत कुमार श्रीवास्तव महाभागाः, येन सह संवादं साधयति अस्माकं सहयोगिनी ऋचा झा। प्रियाः श्रोतारः नमस्कारः। संस्कृत साप्ताहिकी इत्येतत् कार्यक्रमस्य अस्मिन् अङ्के संवादाय अस्माभिः सह विराजते दिल्ली विश्वविद्यालयस्य सहायकाचार्यः डॉक्टर अभिनीत कुमार श्रीवास्तव वर्यः। नमो नमः महोदय। अस्मिन् कार्यक्रमे भवते स्वागतं व्याहरामि। निवेदयामि च यत् भवान् स्वविषये किञ्चित् अस्मद्दर्शकान् बोधयतु। महोदय, मम प्रथमः प्रश्नः वर्तते यत् आधुनिक शिक्षण परम्परायां संस्कृतस्य भूमिका कथं महत्वास्पदा अस्ति। संस्कृतं विश्वस्य महान् रोचक भाषासु प्राचीनतमा श्रेष्ठा च भाषा अस्ति। भारते देवभाषा इति नाम्ना प्रसिद्धा अस्ति। इयं शास्त्रीय भाषा अस्माकं पुरातन सांस्कृतिक विरासतां विशाल भागस्य भण्डारः अपि अस्ति। अस्मिन् सर्वविधं विज्ञानं ज्ञानं वा अस्ति। भाषारूपेण संस्कृतं भाषा विज्ञान विशेषज्ञैः सञ्चारस्य आदर्शमाध्यमम् इति मन्यते। व्यावहारिक स्तरस्य व्याकरणस्य स्वरविज्ञानस्य शब्दावल्याः देवनागरी लिप्याः च दृष्ट्या संस्कृतं सञ्चारस्य कुशलं माध्यमं जातम् अस्ति। आधुनिकयुगे संस्कृतभाषा विश्वस्य वैज्ञानिक भाषासु अन्यतमा इति मन्यते, यस्याः देवनागरी लिपिः विविध संगणक प्रोग्रामेषु सुलभतया उपलभ्यते। समीचीनम्। भवान् वैदिक विद्वान् अस्ति। संस्कृतस्य वैदिक लौकिक स्वरूपयोर्मध्ये कथं सम्बन्धं स्थापयितुं शक्यते? संस्कृत भाषा सहस्रवर्षेभ्यः प्रचलति। अस्तु, अस्मिन् काले अस्य रूपं परिवर्तमानं वर्तते। अस्मिन् भाषायां वैदिककालात् आधुनिककालपर्यन्तं रचना भवन्ति, साहित्यस्य च लेखनम् अभवत्। यस्मिन् दिने लेखन साधनानां विकासः नासीत्, तेषु दिनेषु अपि अस्याः भाषायाः रचनाः मौखिक परम्परा द्वारा प्रचलन्ति स्म। तस्याः परम्परायाः ये रचनाः अद्यत्वे जीविताः सन्ति, ते अक्षरशः संरक्षिताः सन्ति। तेषाम् उच्चारणस्य विधिः अपि समानः, तस्मिन् मौलिकः परिवर्तनः न अभवत्। वैदिक संस्कृतस्य लौकिक संस्कृतस्य च संयोगे रामायण महाभारत इत्यादयः ग्रन्थाः वयं प्राप्नुमः। एतेषां ग्रन्थानां भाषा वैदिक वाक्यानाम् इव सरला अस्ति, जटिल शब्दरूपाणाम् अभावः च अस्ति। एतेषां ग्रन्थानां भाषा विश्व संस्कृत साहित्यस्य विकास मार्गं दर्शितवती अस्ति। अस्तु, भवान् रूसी भाषां जानाति। संस्कृत रूसी भाषयोर्मध्ये कीदृशी समानता वर्तते? पश्यतु, वैज्ञानिकतया संस्कृत भाषा भारत यूरोपीय परिवारस्य भाषा अस्ति। ग्रीक, लैटिन, आंग्ल, रूसी, फ्रेंच, स्पेनिश इत्यादयः यूरोपीय भाषाः अपि अस्य परिवारस्य भाषाः इति उच्यन्ते। अतएव एतेषु भाषासु समानध्वनि अर्थयुक्ताः बहवः शब्दाः दृश्यन्ते। उभयभाषां ज्ञात्वा उभयोः देशयोः संस्कृतिं ज्ञातुं साहाय्यं भवति। महोदय, वर्तमानयुगः आर्टिफिशियल इंटेलिजेंस इत्येतत् सम्बद्धः अस्ति। संस्कृत ज्ञान परम्परायाम् AI इत्येतस्य प्रयोगः कथं कर्तुं शक्यते? संस्कृतस्य समृद्धः इतिहासः अस्ति। इयं भाषा प्रारम्भिक भारतीय गणित विज्ञानाय च प्रयुक्तः आसीत्। संस्कृतस्य व्याकरणं नियमबद्धं, सूत्रात्मकं, तार्किकं च अस्ति, येन एतत् अल्गोरिथम् लेखनस्य अत्यन्तम् अनुकूलं भवति। व्याकरणेन संस्कृतं यन्त्रशिक्षणाय, कृत्रिमबुद्धेः अपि उपयुक्तं भवति। नासा इत्यनेन बहुकालात् एव
अंतरिक्ष संरक्षणार्थम आर्टिफिशियल इंटेलिजेंस कृते संस्कृते रुचिः दर्शिता। संस्कृत भाषायाः प्रयोगः बहु अधिकम् उपयुक्तः भविष्यति इति ज्ञायते, यतः सा कठोर व्याकरण नियमानाम् अनुसरणं करोति। संस्कृतस्य कृते वाक्यविन्यासः सम्यक् क्रमितः अस्ति। यद्यपि संस्कृतवाक्ये शब्दान् पुनः क्रमेण स्थापयसि, अर्थः अपरिवर्तितः एव तिष्ठति। तेषां व्याख्या सर्वदा समाना एव भवति। कृत्रिम बुद्धि अर्थात आर्टिफिशियल इंटेलिजेंस अल्गोरिदम लेखनार्थं जावा, पाइथन, प्रोलॉग, C++ इत्यादीनां कृत्रिम भाषाणाम् उपयोगः भवति। प्राकृतिक भाषा प्रक्रियाकरणस्य NLP अस्मिन् विषये अपि शोधकार्यं प्रचलति। NLP संस्थायाः लक्ष्यम् अस्ति संगणकाः मानवभाषायाम् अवगन्तुं संवादं कर्तुं च शक्नुवन्ति। महोदय, संस्कृत क्षेत्रे आजीविका रूपेण कानि क्षेत्राणि प्रामुख्यं भजन्ते? सामान्यतया न केवलं भारते अपितु विश्वे आंग्लभाषा विज्ञानं च रोजगार भाषा इति मन्यते। परन्तु अधुना एषा मिथ्या महता प्रमाणेन न्यूनं भवति। यदि नूतना शिक्षानीतिः न्यायपूर्वकं प्रामाणिकतया च अनुसरणं क्रियते, तर्हि संस्कृतादि भारतीय भाषाः पूर्णतया रोजगारस्य भाषाः इति पवित्रं लक्ष्यं वयं साधिष्यामः इति दिवसः दूरमपि नास्ति। यतः अधुना संस्कृततः धनं रोजगारं च जनयितुम् अवसरः निरन्तरं वर्धन्ते। कोरोना काले आयुर्वेदस्य योगस्य च उपयोगिता व्यावसायिकता प्रमाणं दृश्यते, यस्मिन् एते क्षेत्राणि रोजगारस्य आयस्य च प्रमुख साधनं जातम्। उदाहरणस्वरूपेण बाबा रामदेवस्य आयुर्वेदेन योगेन च सम्बद्धस्य व्यापारस्य मूल्यं वर्तते। ज्योतिषशास्त्रेण, तन्त्रमन्त्रेण, वास्तुशास्त्रेण च सम्बद्धाः लक्षशः जनाः अपि संस्कृतस्य आधारेण स्वजीविकायाः सञ्चालनं कुर्वन्ति। रामायणस्य भागवतकथायाः च व्याख्याताः पुरोहिताः च संस्कृततः रोजगारं प्राप्नुवन्ति। अधुना तु नासा संस्था संस्कृतं सुपर क्वांटम संगणकानां भाषां कर्तुं प्रयत्नशीलः अस्ति। एतदतिरिक्तं प्रतिवर्षम् आयोजिते संघलोकसेवा आयोगाय, राज्यलोकसेवा आयोगाय च संस्कृत स्नातकाः आवेदनं कर्तुं शक्नुवन्ति। तथा TGT, PGT, सहायक प्रोफेसरः, अनुवादकः, समाचार पाठकः, योग शिक्षकः एतेषु सर्वेषु आजीविकायाः साधनानि अन्वेष्टुं शक्नुवन्ति। महोदय, अस्माभिः सह संवादाय भवते धन्यवादं वितनोमि। नमो नमस्ते। नमो नमः। भो देववाणी प्रियाः श्रोतृवृन्दाः, साम्प्रतं दिग्दर्शं प्रभागम् अभिमुखीकुर्वन्तु, यस्मिन् संस्कृतभाषा सम्बद्धाः अनेकाः सूचनाः भवन्तः श्रोष्यन्ति, येन हि संस्कृतभाषां प्रति देशे कानि कार्याणि प्रचलन्ति तानि ज्ञास्यामः। एनं प्रभागं प्रस्तौति अस्माकं सहयोगिनी निधिः झा। दिल्लीस्थ श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य वेद विभागः, तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य वेदभाष्य विभागश्चेत्यनयोः संयुक्त तत्त्वावधाने ऋग्वेदे वैश्विक चिन्तनमिति विषयमवलम्ब्य 7 दिवसीय राष्ट्रीय स्वाध्याय कार्यशालायाः समुद्घाटनम् अगस्त मासस्य प्रथमे दिनाङ्के सञ्जातम्। कार्यशालायाः उद्घाटनसत्रे मुख्यातिथिरूपेण अनन्त श्री विभूषित परमहंस परिव्राजकाचार्य स्वामी परानन्द तीर्थपादाः, सारस्वतातिथिरूपेण काशी हिन्दू विश्वविद्यालयस्य धर्म विज्ञान संकायस्य संकायाध्यक्षचराः प्रोफेसर भगवत शरण शुक्ल महाभागाः, विशिष्टातिथिरूपेण प्रोफेसर GSR कृष्णमूर्ति महोदयाः, तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिवर्याः, अध्यक्षरूपेण श्रीलाल बहादुर शास्त्री संस्कृत विश्वविद्यालयस्य कुलपतयः प्रोफेसर मुरली मनोहर पाठक महाभागाः,
समुपस्थिताः आसन्। अवधेयं वर्तते यत् कार्यशालेयं मासस्यास्य प्रथमदिनाङ्कतः 7 दिनाङ्कं यावत् प्रचलिष्यति, यस्याम् अनेके विद्वांसः ऋग्वेदे वैश्विकचिन्तनमिति विषयमाधृत्य स्वकीयविचारान् प्रकटयिष्यन्ति। साम्प्रतं समयो वर्तते बालकानां प्रमोदनाय, बालानां मनोरञ्जनाय। अधुना वयम् अग्रे प्रचलामः बालवल्लरी प्रभागं प्रति। प्रभागेऽस्मिन् बालेभ्यः कर्णप्रियां कविताम् आदाय उपस्थिता अस्ति मम सहयोगिनी साधना शर्मा। बालाः, अद्य अहं वर्षर्तौ एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति वर्षे वर्षे आगच्छ। वर्षे वर्षे आगच्छ, अपरस्मिन् दिवसे आगच्छ। कृष्णः क्रीडितुमिच्छति, रामः खेलितुमिच्छति। प्रियाः बान्धवाः, भारतम् एकम् अद्वितीयं राष्ट्रम् अस्ति। देशोऽयं विविध संस्कृति ज्ञान भाषायुतो वर्तते। एक भारत श्रेष्ठ भारतम् इत्यस्य प्रभागस्य अन्तर्गतं विविधानां संस्कृतियुतानां जनानां मध्ये इतोपि सामान्य भावनायाः सम्प्रसारणं भवेदिति, येन हि भारतस्य परस्पर क्षमता विश्वासश्च संवर्धयिष्यति। आगच्छन्तु, शृण्वन्तु च अस्माकं सहयोगिनी मुदिता वेतालः किं कथयति अस्मिन् सन्दर्भे। प्रथमं वाक्यमस्ति त्रिवर्णध्वजः भारतस्य राष्ट्रीय ध्वजः अस्ति। पहला वाक्य है भारत का राष्ट्रीय ध्वज तिरंगा झंडा है। बंगाली में भारतेर जातीयो पताका तिरंगा पताका। द्वितीयं वाक्यमस्ति राष्ट्रीय ध्वजस्य मध्ये नीलवर्णस्य चक्रः अस्ति। दूसरा वाक्य है राष्ट्रीय ध्वज के बीच में नीले रंग का चक्र है। बंगाली में जातीय पताकार माझखाने एकटी नील वृत्त रयेछे। तृतीयं वाक्यमस्ति ध्वज मध्ये चक्रे 24 अराः सन्ति। तीसरा वाक्य है ध्वज के मध्य में स्थित चक्र में 24 तीलियां हैं। बंगाली में जातीय पताकार माझखाने अवस्थित चक्रे 24 मुखपात्र रयेछे। चतुर्थं वाक्यमस्ति एते अराः अहोरात्रं परिश्रमस्य परिचायकाः सन्ति। चौथा वाक्य है यह तीलियां अहर्निश परिश्रम करने का परिचायक हैं। बंगाली में एई मुखपात्र किंबा अहर्निश दिन रात्र परिश्रमेर लक्षण। पंचमं वाक्यमस्ति देशे राष्ट्रीय उत्सवेषु त्रिवर्णध्वजस्य ससम्मानम् उत्तोलनं भवति। पांचवा वाक्य है पूरे देश में राष्ट्रीय उत्सवों पर तिरंगा झंडा फहराया जाता है। बंगाली में सारा देशे जातीय उत्सवे तिरंगा पताका उत्तोलन करा होय। धन्यवादाः। मित्राणि, अधुना कालोऽयं समागतः समापनस्य। अग्रिमे नवीनाङ्के पुनः मिलामः वार्ताभिः सह। तावत्पर्यन्तं प्रणमामि, नमस्करोमि च।